ओम अग्नये तेजधिपतये मेषरूढाय कपिले महिषारूढाय नीलवर्णाय दण्डहस्ताय सपरिवाराय नमः। जमाय उदकस्पर्श। ओम नैऋत्याय वृषाधिपतये स्थितरूढाय श्यामाय प्राणाधिपतये मृगारूढाय धूम्रवर्णाय अंकुशहस्ताय सपरिवाराय नमः। वायुभ्ये कुबेराय यक्षाधिपतये अश्वरूढाय गदाहस्ताय स्वहस्ताय सपरिवाराय नमः। ईशानाय ब्रह्मणे सर्वलोकाधिपतये हंसवाहनाय रक्तवर्णाय कमण्डलुहस्ताय सपरिवाराय नमः। ब्रह्माय ओमनन्ताय सर्वमाधिपतये कर्मरूढाय शुक्लवर्णाय चक्रहस्ताय सपरिवाराय नमः। अनन्ताय। एनः।